ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। गतपाठे तावत् वयं पठितवन्तः यत् तत्र अ इति यत् सूत्रं भवति तस्य समग्राम् अष्टाध्यायीं प्रति असिद्धत्वं भवति इति अस्माभिः पठितं। तत्र तस्य असिद्धत्वं कथं भवति इति परिज्ञानाय अस्माभिः पूर्वत्रासिद्धम् इति किञ्चन विशिष्टं शास्त्रम् आरब्धं वर्तते। पूर्वत्रासिद्धम् इति सूत्रस्य पदच्छेदः अपि च तत्र किं पदं कस्यां विभक्तौ भवति इति विचारः, किञ्च तत्सम्बद्धशब्दद्वयस्य अस्माभिः तत्र अर्थः ज्ञातः। नाम अष्टाध्याय्याः भागद्वयेन तत्र लब्धस्य भागद्वयस्यापि यद्यद् नाम भवति, नाम एतस्य सूत्रस्य अर्थपरिज्ञानाय यद्यन्नामकरणं तत्र शास्त्रकारैः सरलतया अवबोधाय कृतं वर्तते, तच्च अस्माभिः श्रुतं। सप्त अध्यायाः अपि च अष्टमाध्यायस्य एकः पादः इति एतावान् भागः सपादसप्ताध्यायी इत्युच्यते। किञ्च तत्र त्रयः ये पादाः अवशिष्यन्ते ते पादाः अष्टमाध्यायस्य त्रयः पादाः ये सन्ति ते पादाः तत्र त्रिपादी इति नाम्ना व्यवह्रियते इति अस्माभिः दृष्टम्। अन्तिमा च पङ्क्तिः अस्माभिः पठिता आसीत् गतपाठे। उपरितनं तु कृत्सनं सूत्रजालं त्रिपादीति व्यवह्रियते इति स्थितिः इति। ततः अग्रे तत्र यदीदं सूत्रम् इति इत्यादि पङ्क्तितः आरभ्य अस्माभिः पठनीयं वर्तते भवतु। एवञ्च एतावान् विशेषः अस्माभिः गते पाठे चर्चितः। सः 22 पाठः आसीत्। अद्यतनः पाठः अस्माकं 23 पाठः भवति। 23 पाठमादाय अस्माभिः अत्र विचारः अधुना अस्ति कर्तव्यः। तत्र अग्रे तत्र यदीदं सूत्रम् इति या पङ्क्तिः व्याख्यातुः वर्तते तस्याः पङ्क्तेः पठनीयम् इति मया यदुक्तं, तत्र तस्याः ततः नाम व्याख्यातुः पङ्क्तीनां पठनात् पूर्वम् अथवा व्याख्यातुः विवरणस्य पठनात् पूर्वं तत्र केचन विषयाः मया भवतां सविधे वक्तव्याः सन्ति। वस्तुतः ते विषयाः के इति चेत् सूत्रार्थः यः कृतः वर्तते तस्य सूत्रस्य उदाहरणानि अस्माभिः एकवारं द्रष्टव्यानि सन्ति। व्याख्यागतं विचारम् अदृष्ट्वा एतदहं किमर्थं कुर्वन् अस्मि, भवतां सरलता भविष्यति व्याख्यानस्य अवगमनाय। व्याख्याता किं कथयितुम् इच्छति इति तस्य इतोपि स्पष्टतया अवगमनं भविष्यति। अस्तु, तर्हि वयं तत्र यदीदं सूत्रम् इति व्याख्यायाः पठनादपि पूर्वं केवलस्य मूलभागस्य चर्चाम् इदानीं कुर्वन्तः स्मः। अतः सद्यः व्याख्यां त्यजन्तु। व्याख्यां निश्चयेन वदिष्यामि, व्याख्यायाः समन्वयनं निश्चयेन करिष्यामि, परन्तु ततः पूर्वं भवद्भिः सद्यः सूत्रमेव अत्र श्रोतव्यं वर्तते। सूत्रस्य च अर्थः, तस्य च यथा यथा अहम् उदाहरणेषु भवतां कृते प्रवृत्तिं कृत्वा दर्शयिष्यामि तद् सर्वम् अपि भवद्भिः ज्ञातव्यं वर्तते। लक्ष्यं तु वर्तते तत्र इति सूत्रद्वारा तत्र विवृतस्य संवृतत्वं यद् विहितं तस्य विधानस्य सम्यक्तया ज्ञानम्, अपि च ह्रस्वस्य अवर्णस्य विवृतत्वविधानम् अपि संवृतत्वविधानम् अपि। प्रक्रियादशायां तस्य विवृतत्वं, प्रयोगवेलायां तु संवृतत्वम् इति
अस्य सिद्धान्तस्य सूत्रकार मतानुसारं परिपुष्टिः अथवा सिद्धिः अस्माभिः कर्तव्या वर्तते इति अस्माकं लक्ष्यं वर्तते। परन्तु तत् कदा सेत्स्यति? यदा पूर्वत्रासिद्धमिति सूत्रं पूर्णतया अवगतं भविष्यति। अतः अहं सद्यः व्याख्यां त्यक्त्वा अत्र मूलस्य एव चर्चां करिष्यामि। मूले अपि सूत्रार्थस्य चर्चां करिष्यामि। सूत्रार्थञ्च उदाहरणे संस्थाप्य भवतां कृते कथयिष्यामि। सूत्रार्थः एषः सर्वोऽपि कथं लब्धः इति तु अस्माभिः व्याख्यां पठित्वा ज्ञास्यते। अग्रे किञ्चित् अधुनापि ज्ञास्यते, किञ्चित् व्याख्यां पठित्वा अपि ज्ञास्यते। अस्तु, पूर्वं किं वदति? पूर्वत्रासिद्धं मूले किम् उक्तवान्? अधिकारोऽयं, नाम अयम् अधिकारः वर्तते इत्यर्थः। तत्र षड्विधानि सूत्राणि भवन्ति इति वयं जानीमः। संज्ञा च परिभाषा च विधिर्नियम एव च अतिदेशोऽधिकारश्च षड्विधं सूत्रलक्षणम् इति मया पूर्वमेव उक्तमासीत् भवतां सविधे हलन्त्यमिति सूत्रारम्भसमये एव। समीचीनं। तर्हि तत्र मया इदमपि उक्तमासीत्, यथा यथा सूत्राणि यत्र यत्र आगमिष्यन्ति, नाम संज्ञासूत्रं यत्र आगमिष्यति, अधिकारसूत्रं यत्र आगमिष्यति, विधिसूत्रं यत्र आगमिष्यति, तत्तत् समये एव तेषां विषये, तेषां लक्षणविषये अपि अस्माभिः वक्ष्यते। तत्र संज्ञाविषये तु उक्तमेव, नाम सम्यक् ज्ञायते अनया सा संज्ञा। संज्ञां निमित्तीकृत्य विहितं सूत्रं संज्ञासूत्रं भवति। संज्ञायाः तत्र अपरमपि लक्षणं भवन्तः बुद्धौ स्थापयितुं शक्नुवन्ति। संज्ञी प्रत्यायकं सूत्रं संज्ञासूत्रं वर्तते। नाम संज्ञायाः संज्ञिनश्च प्रत्यायनं, नाम अवबोधं येन सूत्रेण क्रियते तत् सूत्रं संज्ञासूत्रं भवति। यथा वृद्ध्रादैच्, संज्ञा का वर्तते? वृद्धिः वर्तते। संज्ञिनः के वर्तन्ते? संज्ञा येषां वर्तते इति संज्ञिनः। संज्ञिनः के सन्ति इति चेत् आ, ऐ, औ एते संज्ञिनः सन्ति। एवं खलु? हलन्त्यम् इत्यनेन का संज्ञा क्रियते? इत् इति संज्ञा विधीयते। तर्हि इत् इति संज्ञा केषाम् इति चेत् हलां। हलः तत्र संज्ञिनः वर्तन्ते। एवमेव संज्ञासंज्ञिनोः कश्चन सम्बन्धविशेषः अवश्यं संज्ञायाम् उच्यमानायां पुरतः आयात्येव। अपि च संज्ञासंज्ञि प्रत्यायकं सूत्रं संज्ञासूत्रं भवति। परिभाषासूत्रविषये तत्रैव कथयिष्यामि, यत्र परिभाषासूत्रसन्दर्भे चर्चा भविष्यति। सद्यः अस्माकं पुरतः तत्र अधिकारसूत्रम् उपस्थितं वर्तते। अधिकारसूत्रस्य अपि लक्षणं भवति। यद्यपि तत्र व्याख्यायामपि वयं पठिष्यामः, परन्तु तस्य अपि एकं लक्षणं भवन्तः शृण्वन्तु। एकस्य उपात्तस्य अन्यत्र व्यापारः अधिकारः भवति। क्षन्तव्यः, एकत्र उपात्तस्य अन्यत्र व्यापारः अधिकारः भवति। नाम एकत्र उपात्तस्य नाम गृहीतस्य अथवा पठितस्य, नाम एकत्र यस्मिन् स्थाने सः पठ्यते तत्र तस्य व्यापारः न भवति, परन्तु अन्यत्र, नाम यावत्पर्यन्तं तस्य अधिकारस्य परिधिः शास्त्रकारेण उपनिबध्यते तावत्पर्यन्तं तस्य व्यापारः भवति। नाम व्यापारः नाम तस्य क्रियान्वयनं भवति, तस्य प्रवृत्तिः भवति। अतः यत्र सः स्वयं तिष्ठति तत्र तस्य किमपि कार्यं न भवति, परन्तु यत्र पर्यन्तं तस्य परिधिः भवति, यावत्पर्यन्तं तस्य तत्र क्षेत्रं भवति तावत्पर्यन्तं तस्य यदि व्यापारः गम्यमानः भवति, तर्हि तादृशः व्यापारः एकत्र उपात्तस्य, नाम एकत्र पठितस्य अन्यत्र यः व्यापारः वर्तते, या संगतिः वर्तते अथवा या प्रवृत्तिः वर्तते, यस्य प्रवृत्तिः वर्तते सः तद् अधिकारसूत्रम् इत्युच्यते। अपरमपि एकं लक्षणम् अधिकारस्य भवति। स्वदेशे फलशून्यत्वे सति उत्तरोत्तरं फलजनकत्वं अधिकारलक्षणं भवति। अस्य अर्थः कः? पुनः वदामि। स्वदेशे फलशून्यत्वे सति, नाम यत्र सः पठ्यते,
पूर्वं यद् मया लक्षणम् उक्तं तस्य एव प्रकारान्तरेण कथनम् अस्ति, नूतनः विषयः कोऽपि नास्ति। पूर्वं मया किमुक्तम्, एकत्र उपात्तस्य अन्यत्र व्यापारः अधिकारः इत्युक्तं। तत्र स्वदेशे फलशून्यत्वे सति उत्तरोत्तरं फलजनकत्वम् इति मया उक्तं। द्वितीयं लक्षणं नाम स्वदेशे यत्र सः तस्य स्वकीयः देशः वर्तते, नाम यत्र पठितं वर्तते तद् अधिकारसूत्रम् अष्टाध्याय्यां, तत्र तु तस्य फलशून्यत्वं भवति, तत्र तस्य फलविशेषः यः कोऽपि नास्ति। पुनः उत्तरोत्तरं यावत्पर्यन्तं तस्य क्षेत्रं वर्तते, उत्तरोत्तरं तावत्पर्यन्तं तस्य फलजनकत्वं वर्तते, तावत्पर्यन्तं सः फलं जनयति स्व अनुवर्तनाद्वा अधिकाराद्वा अथवा विशिष्टार्थकथनाद्वा। अतः तादृशं सूत्रम् अधिकारसूत्रं भवति इति अस्माभिः भवति ज्ञातव्यं। समीचीनम्, अस्तु। तर्हि तत्र एतावता अस्माभिः षड्विधेषु सूत्रेषु द्वयोः सूत्रयोः तत्र विषये चर्चा कृता। अन्यानि सूत्राणि यत्र यथा परिभाषासूत्रं वर्तते, विधिसूत्रं वर्तते, नियमसूत्रं वर्तते, अधिदेशसूत्रं वर्तते, एतानि अन्यानि सूत्राणि यत्र यत्र आगमिष्यन्ति तत्र तत्रैव वदिष्यामि, भवतु नाम। परन्तु षड्विधानि सूत्राणि कानि कानि इति तु अस्माकं बुद्धौ निश्चयेन एव भवेत्। अस्तु, आम्, तर्हि अधिकारोऽयम् इत्युक्तम्। अग्रे पश्यन्तु, मूले सूत्रार्थं पश्यन्तु। तेन सपादसप्ताध्यायीं प्रति त्रिपादी असिद्धा इति, नाम सपादसप्ताध्यायी आवर्तन। एषः अर्थः कुतः आगतः भवन्तः तत्र स्वयमेव ज्ञातुं शक्नुवन्ति। यत् एषः अर्थः कुतः आगतः इति चेत् पूर्वत्र सिद्धम् इति क्व पठितम्? अष्टमाध्यायस्य द्वितीयाध्यायस्य प्रथमम् अष्टमाध्यायस्य द्वितीयपादस्य प्रथमं सूत्रं भवति। ततः पूर्वम् अष्टाध्याय्याः कियान् भागः वर्तते? सपादसप्ताध्यायी वर्तते, सपादसप्त अध्यायाः वर्तन्ते। अग्रे कियदवशिष्टम् अस्ति? त्रयः पादाः अवशिष्टाः सन्ति। अतः अयम् अर्थः आयाति। नाम पूर्वत्र इत्यस्य कः अर्थः उक्तः आसीत्? पूर्वस्मिन् सति असिद्धं न सिद्धं, नाम अग्रे यद्विद्यमानं वर्तते तद् असिद्धं वर्तते, नास्ति तदिति। अतः एतादृशः अर्थः आयाति। पश्यन्तु, तेन नाम एतेन अधिकारेण सपादसप्ताध्यायीं प्रति त्रिपादी या वर्तते सा असिद्धा भवति। सा त्रिपादी नास्ति एव, तस्याः त्रिपाद्याः अविद्यमानत्वं वर्तते। परन्तु कां प्रति? सपादसप्ताध्यायीं प्रति इति न विस्मर्तव्यम्। सपादसप्ताध्याय्याः कृते सा त्रिपादी नास्ति, अस्माकं कृते तु अस्ति। वयं तु अध्येतारः, वयं तु पाठकाः, वयं तु अन्वाख्यातारः, शब्दस्य अन्वाख्यातारः वयं वर्तामहे। एवं खलु? अतः तत्र एवं रीत्या सूत्रार्थः अग्रेपि अस्ति, परन्तु अहम् एतावतः एव सूत्रार्थस्य कृतस्य उदाहरणं भवतां पुरतः उपस्थापयामि। अत्रैव स्पष्टता कर्तव्या, सरलतया उपस्थापयामि। अग्रे यद् सूत्रार्थस्य द्वितीयं यद् वाक्यं वर्तते तस्यापि उदाहरणं दृष्ट्वा वयं व्याख्यायां प्रविशामः। ततः तत्र किञ्चित् अस्माकं नाम मूलस्य तु समग्रां स्पष्टतां कृत्वा वयं व्याख्याने अवतरिष्यामः। पुनः व्याख्याने गत्वा वयम् इतोपि विशिष्टान् विचारान् श्रोष्यामः। भवतु। सपादसप्ताध्यायीं प्रति त्रिपादी असिद्धा इत्युच्यते आचार्येण पाणिनिना। किमर्थमिदमुच्यते? सपादसप्ताध्यायी अस्ति, तस्याः दृष्टौ त्रिपादी एव नास्ति। यथा जम्मूकश्मीरादारभ्य अत्र कन्याकुमारीं यावत् चिन्तयन्तु, सपादसप्ताध्यायाः वर्तन्ते। तस्य दृष्टौ अग्रे श्रीलङ्का नास्ति एव, न जानाति एव। यद्यपि वयं जानीमः, परन्तु एकम् उदाहरणाय वदामि, विनोदाय च वदामि। अग्रे श्रीलङ्का अपि वर्तते इति सः न जानाति। अग्रे किमपि नास्ति, जलमेव अस्ति, तावदेव, अन्यत् किमपि नास्ति इति तद्वत्। यद्यपि लोकः तु जानाति, परन्तु अत्र अष्टाध्याय्यां तद्वत् या सपादसप्ताध्यायी वर्तते तस्याः तावदेव संसारः, तावदेव जगत्। ततः अग्रे अपि सूत्रप्रपञ्चं वर्तते, त्रयः पादाः इतोपि वर्तन्ते इति सपादसप्ताध्यायी
न जानाति तस्याः दृष्टौ अग्रे यत्किमपि किमपि नास्ति एव अविद्यमानत्वम् एव वर्तते असिद्धत्वं वर्तते तर्हि तेन कः अर्थः गम्यते नाम त्रिपादी एव यदि नास्ति तर्हि त्रिपाद्यां विद्यमानानि सूत्राणि अपि न सन्ति त्रिपाद्यां विद्यमानानि सूत्राणि अपि यदि न सन्ति तर्हि तैः कृतं कार्यमपि सपादसप्ताध्यायी न जानाति अर्थात् सपादसप्ताध्याय्यां विद्यमानानि सूत्राणि न जानन्ति इत्यर्थः समीचीनं ततः अस्य उदाहरणम् एकं वदामि भवन्तः ध्यानेन शृण्वन्ति अवगच्छन्ति चापि इति अहं भावयामि एकः प्रयोगः हरिशब्दः अस्ति तस्य सप्तमी विभक्तौ एकवचने कः प्रयोगः भवति हरौ अस्तु संबोधने कः प्रयोगः भवति हरे इति हरि कस्यचित् नाम हरि वर्तते हरिः इति वर्तते तस्य सम्बोधनं कर्तव्यं तर्हि किं कथयेम हरे आगच्छतु उपविशतु हरे एवं रीत्या सम्बोधनं कुर्मः तत्र किञ्चन वाक्यम् अवधानेन शृण्वन्तु हरे इह आगच्छतु इह अर्थात् अत्र इत्यस्मिन् अर्थे उपयुज्यते इह इति अव्ययं हरे अत्र तत्र अत्र न प्रयुञ्ज्महे इह इति प्रयुञ्ज्महे कुतः यतः उदाहरणं तथा अपेक्षितमस्ति अत्र अतः हरे इह आगच्छतु अस्य वाक्यस्य पदद्वयम् अत्र उदाहरणत्वेन वयं स्वीकुर्मः हरे इह इति हरे इह इत्यवस्थायां तत्र हरे इत्यत्र रेफात् परः यः एकारः एवर्णः तस्य एवर्णस्य स्थाने अय आदेशः केन सूत्रेण इति चेत् एचो यवायावः इति एकं सूत्रं वर्तते भवन्तः पुरतः टिप्पणीपुस्तिकां स्थापयन्तु लेखनीं च गृह्णन्तु लिखन्तु हरे इह हरे इह इत्यवस्थायां सूत्रं लिखन्तु दक्षिणतः सूत्रं वामतः प्रक्रियां लिखन्तु एचो यवायावः समीचीनं तस्य संख्याम् अवश्यं लिखन्तु संख्याम् अहं भवतां कृते वदामि षष्ठाध्यायः भवति प्रथमः पादः भवति 78तमं सूत्रं भवति 78तममेव वा एकक्षणं दृष्ट्वा वदामि एचो यवायावः आम् 78तमं सूत्रमेव भवति तर्हि 6178 इति अवश्यं लिखन्तु एतत् सर्वं भवन्तः न लिखन्ति यदि अग्रे अवगमनं न भविष्यति 6178 इति एचो यवायावः इत्यनेन सूत्रेण हरे इह इत्यवस्थायां हरे इह इति पृथक् पृथक् पदद्वयं वर्तते हरे इह इत्यवस्थायां हरे इत्यत्र रेफोत्तरवर्तीयः एकारः तस्य एकारस्य अय् इति आदेशः क्रियते यकारान्तः आदेशः अय् इति का स्थितिः जायते हर् अय् इति अपि च अग्रे किं पदमस्ति इह हर् हरि इत्यत्र यदा एकारस्य अय इति कृतः तर्हि हर् इति रेफान्तता एव अवशिष्यते तस्य तर्हि स्थितिः का जायते हर् अय् इह समीचीनं मेलयामः हर् इत्यस्मिन् अयं मेलयामः कथं लिखामः तर्हि हरय हरय यकारान्तता भवति हरय इह समीचीनं हरय इह इत्यवस्थायाम् अत्र यः यकारः वर्तते तस्य लोपः क्रियते एकेन सूत्रेण तत् सूत्रं भवति लोपः शाकल्यस्य लिखन्तु दक्षिणतः लोपः शाकल्यस्य इत्यस्य सूत्रसङ्ख्या अपि अवश्यं लेखनीया सूत्रसङ्ख्या का वर्तते अष्टमाध्यायः भवति तृतीयः पादः भवति
नवदशं सूत्रम् इदं भवति। 8 3 19 8 3 19 एतत् अष्टमाध्याये विद्यमानं सूत्रं। किं सूत्रं? लोपशाकल्यस्य अथवा लोपः शाकल्यस्य इति। एतेन सूत्रेण हाराय्य इह इत्यत्र यः य-वर्णः अस्ति किल, तस्य यकारस्य लोपः क्रियते। किम् अवशिष्यते? हरा इह इति अवशिष्यते। समीचीनं। पुनः स्मरन्तु, अत्र अयादेशः अस्माभिः कृतः एचोयवायावः इत्यनेन। तदनन्तरं यकारलोपः अयादेशानन्तरं यः लब्धः यवर्णः तस्य यकारलोपः कृतः अस्माभिः लोपशाकल्यस्य इत्यनेन सूत्रेण। समीचीनम्। अत्र अवधानं कुर्वन्तु। एचोयवायावः इति यत् सूत्रं वर्तते, तत्सूत्रं कुत्र वर्तते? लोपशाकल्यस्य इति च सूत्रं कुत्र वर्तते इति चेत् अष्टाध्याय्याः द्विधा अस्माभिः यः विभागः अधुनैव कृतः, सपादसप्ताध्यायी त्रिपादी च, तर्हि द्वयोः सूत्रयोः मध्ये का सपादसप्ताध्यायी वर्तते अथवा सपादसप्ताध्याय्यां कः वर्तते इति चेत् एचोयवायावः। त्रिपाद्यां कः वर्तते इति चेत् लोपशाकल्यस्य। समीचीनम्। एकं सूत्रमपि वयं सपादसप्ताध्यायी इति नाम्ना व्यवहर्तुं शक्नुमः। सर्वेपि सप्त अध्यायाः, अष्टमाध्यायस्य च एकः पादः, एतावान् सर्वोपि परिधिः तत्र सपादसप्ताध्यायी इति नाम्ना व्यवहर्तुं शक्यते। एवमेव त्रिपाद्यामपि एकं किञ्चन सूत्रमपि त्रिपादी इति नाम्ना व्यवहर्तुं शक्यते। सर्वाणि त्रिपाद्यां विद्यमानानि सूत्राणि अपि त्रिपादी इति नाम्ना व्यवहर्तुं शक्यन्ते। समीचीनम्। कथं व्यवहर्तुं शक्यन्ते इति तु गच्छता कालेन भवन्तः अग्रे अग्रे पठिष्यन्ति। भवतु। इदानीम् अग्रिमः विचारः अत्र। क्व स्मः वयम्? अस्माकं सविधे का स्थितिः लब्धा वर्तते? हरा इह इति स्थितिः लब्धा वर्तते। हर इह इत्यवस्थायां तत्र एकं विधानम् इतोपि प्राप्तं भवति। तच्च विधानम् उच्यते गुणः। कः? गुणः। हर इह। गुणः केन क्रियते? गुणसन्धिः इति वा कथयन्तु। गुणः केन क्रियते इति चेत् सूत्रं वर्तते आद्गुणः। लिखन्तु दक्षिणतः। तस्य सूत्रसङ्ख्यामपि लिखन्तु, पश्यन्तु, वदामि। षष्ठाध्यायः भवति, प्रथमः पादः भवति, सप्ताशीतितमं सूत्रं भवति अथवा सप्ताशीतं सूत्रं भवति। 6187 इति सूत्रसङ्ख्या भवति। 6187। तेन सूत्रेण अत्र गुणः भवेत् इति अस्माकं भाति। कुतः? यतः आदुगुणः इति सूत्राय यद्यदपेक्षितं तत्सर्वम् अस्ति। गुणसन्धेः एकं प्रसिद्धम् उदाहरणं चिन्तयन्तु। उपेन्द्रः श्रुतं स्यात् उदाहरणं, नापि श्रुतं स्यात् अधुनैव शृण्वन्तु। तत्र पूर्वपदं भवति उप, उत्तरपदं भवति इन्द्र। पूर्वपदस्य अन्ते अकारः भवति, उत्तरपदस्य आरम्भे इन्द्र इत्यस्य इत्यर्थः इकारः भवति। उभयोः अपि स्थाने ए इति गुणः भवति। अतः मेलनेन उपेन्द्रः इति रूपं सिद्ध्यति। सा सर्वापि स्थितिः अत्र अस्माकं पुरतः दृश्यमाना वर्तते, वा न वा? हर इह। हर इत्यत्र यकारलोपानन्तरं रेफात् परः कः वर्तते? अ अस्ति, यः आदुगुणः इति सूत्रस्य कृते अपेक्षितः। तस्मात् परतः कः वर्णः वर्तते इति चेत् इह इत्यस्य इ इति वर्णः वर्तते, यः अपि आदुगुणः इत्यस्य सूत्रस्य कृते अपेक्षितः वर्तते। कथम् अपेक्षितः वर्तते, किमर्थम् अपेक्षितः वर्तते इति तु वयम् आदुगुणः इति सूत्रपठनसमये अग्रे ज्ञास्यामः। सन्धिप्रकरणे अवर्णात् अचिपरे पूर्वपरयोः गुण एकादेशो भवति इति तस्य सूत्रार्थेन स च सूत्रार्थः कथं लभ्यते इति सर्वं वयं सन्धिप्रकरणे ज्ञास्यामः। अस्तु,
तर्हि अत्र आदुगुणः इत्यस्मै सूत्राय यद्यद् अपेक्षितं तत्तत् सर्वम् अस्ति। तथा चेत् गुणः स्यात् खलु। परन्तु गुणः स्यात् यदि तर्हि रूपं किं स्यात्? उप इन्द्रः उपेन्द्रः इतिवत् हर इह हरेः इति रूपं स्यात्। परन्तु तद्रूपं नापेक्षितं। हरेः इति रूपम् अनिष्टं रूपं। हरेः आगच्छ असाधुप्रयोगः। कुतः असाधुप्रयोगः इति चेत् तत्र संस्कृतभाषायां तादृशः व्यवहारः नास्ति। तर्हि किं कर्तव्यं? तर्हि युक्त्या अस्य निवारणं कर्तव्यं। युक्तिः का? सा एव अस्माभिः पठ्यमाना वर्तते, एवं किल? व्याकरणस्य तु धर्मः एव अयं यत् असाधुशब्देभ्यः साधुशब्दानां पृथक्करणम्। अयं शब्दः साधुः अयम् असाधुः इति विवेचनपूर्वकं शब्दस्य अर्थपरिज्ञानं। यतः शब्दस्य यावत्पर्यन्तं सम्यक्तया अर्थबोधः न स्यात्, अयं शब्दः साधुः अयम् असाधुः अस्य अयमर्थः अस्मात् पदात् अयमर्थः बोधव्यः इत्यादि प्रकृतिप्रत्ययविज्ञानपूर्वकं यदि ज्ञानं न स्यात् तर्हि वेदस्य परिज्ञानं न सुतरां भवति। यश्च शब्दज्ञः स एव वेदरक्षकः। अत एव भाष्यकारः रक्षार्थं हि वेदानाम् अध्येतव्यं व्याकरणं ब्राह्मणेन निष्कारणो षडङ्गो वेदो अध्येतव्यः ज्ञेयः। तत्रापि प्रधाने कृतः यत्नः फलवान् भवति इति कथयति भाष्यकारः। नाम प्रधानम् अङ्गमिदं किं? व्याकरणं मुखं स्मृतम् इति। मुखमेव नास्ति तर्हि कस्यापि व्यक्तित्वस्य परिचयः एव न जायते। मुखेनैव परिचयः भवति, मुखं प्रधानं भवति। अतः प्रधानं च षट्सु अङ्गेषु व्याकरणम् इति कथयति भाष्यकारः पतञ्जलिः, एवं किल? ततः अग्रे कथयति तत्रैव पस्पशान्निके पठिष्यामः। अस्माकं लक्ष्यमस्ति अग्रिमं समग्रां कौमुदीं समाप्य वयं महाभाष्यं पठिष्यामः। कैयट उद्योतसहितं महाभाष्यं समग्रमाद्योपान्तम् एवमेव ध्वनिरूपेण लप्स्यते श्रोतॄणां कृते। अस्तु, प्रसङ्गवशात् कथयन्नस्मि। यद्यपि अत्र किञ्चित् धारातः किञ्चिदिव बहिः गतवान् अस्मि जानामि, परन्तु अपेक्षितमिदम्, अतः वदन्नस्मि। प्रधाने च कृतः यत्नः फलवान् भवति। प्रधानं च षट्सु अङ्गेषु व्याकरणं प्रधाने च कृतः यत्नः फलवान् भवति। नाम इतः एव आरभ्य वेदरक्षायाः सोपानानाम् आरोहणं भवति अथवा वेदरक्षा सम्भवति। यदि व्याकरणं नास्ति तर्हि वेदरक्षा स्वप्ने अपि न चिन्तनीया। तत्सर्वं वयं पस्पशान्निके विस्तरेण पठिष्यामः। भवतु। एवं तर्हि हरेः इति प्रयोगः यः लब्धः, यः अत्र जायमानः वर्तते, यस्य यं प्रयोगमादाय अत्र विप्रतिपत्तिः जायमाना वर्तते, तस्मात् कथं निवृत्तिः स्यात् इति चेत् तदर्थमेव पूर्वत्र सिद्धं। पश्यन्तु, कः सूत्रार्थः पठितः? सपादसप्ताध्यायीं प्रति त्रिपादी असिद्धा इत्युक्तम्। सपादसप्ताध्यायी का वर्तते इति चेत् येन गुणः क्रियमाणः वर्तते। यद्यपि येन अयादेशः कृतः सापि सपादसप्ताध्यायी एव आसीत्, एचोयवायावः, तदपि बुद्धौ स्थापयन्तु। परन्तु सद्यः विचारः इदानीं कः जायमानः वर्तते? गुणः भवतु वा न वा भवतु, नाम यलोपः त्रिपाद्या यः यलोपः कृतः, त्रिपादी का? लोपशाकल्यस्य। त्रिपाद्या यः यलोपः कृतः तस्य यलोपस्य सत्यं त्रिपाद्या यः यलोपः कृतः तस्मात् यलोपात् परं तत्र गुणः भवतु वा न वा भवतु। अतः गुणः कः वर्तते इति चेत् सपादसप्ताध्यायी वर्तते। सपादसप्ताध्याय्यां गुणः अन्तर्भवति। कुतः? यतः षष्ठाध्यायस्य प्रथमे पादे तत् सूत्रं वर्तते इति अधुनैव उक्तम्। षष्ठाध्यायस्य प्रथमः पादस्तु सपादसप्ताध्याय्यामेव खलु अन्तर्भवति। अतः तस्य दृष्टौ, कस्य दृष्टौ? आदगुणः इति सूत्रस्य दृष्टौ, अथवा प्रकारान्तरेण कथयामि चेत् सपादसप्ताध्याय्याः दृष्टौ
त्रिपादी अर्थात लोपशाकल्यस्य इति नास्ति एव, तन्नास्ति एव। तन्नास्ति यदि तर्हि तेन कृतं कार्यमपि नास्ति। तेन किं कार्यं कृतं? तेन यलोपः कृतः। नाम प्रकृते यः यवर्णः वर्तते तस्य लोपः कृतः। तञ्यलोपम् आदुगुणः न जानाति। कुतः? तस्य दृष्टौ लोपशाकल्यस्य एव नास्ति, तर्हि तेन विहितः यलोपः अपि कुतः? सः तु यकारस्य लोपं न पश्यति, परन्तु यकारम् एव पश्यति। आम्, यकारं तु सः जानाति। सपादसप्ताध्यायी मिथः परिचिता अस्ति, यतः लोपशाकल्यस्य का क्षन्तव्य एचो एवायावः का सूत्रसङ्ख्या षष्ठाध्यायस्य प्रथमपादस्य अष्टसप्ततितमं सूत्रं 78 पूर्वं वर्तते। कस्मात्? आदुगुणः इत्यस्मात्। आदुगुणः 87तमं सूत्रम्। एचो एवायावः इत्यपि सपादसप्ताध्यायी, आदुगुणः इत्यपि सपादसप्ताध्यायी। कुटुम्बिनौ स्तः एतौ। कुतः? एकमेव कुटुम्बं वर्तते, अतः स्वकीये कुटुम्बे विद्यमानाः सन्ति ये सदस्याः तान् सर्वान् अपि जानीतः एतौ। एवं किल? अतः आदुगुणः आदुगुणः इति या सपादसप्ताध्यायी सा सपादसप्ताध्यायी, एचो यवायावः या अपरा सपादसप्ताध्यायी वर्तते, तया सपादसप्ताध्याय्या विहितः यः अयादेशः तम् अयादेशं तु जानाति। अस्तु, गुणः तत् पश्यति। आम्, अयादेशः कृतः, मम गृहस्थेन एव केनचित् अयादेशः कृतः, अतः अस्तु अहम् अयादेशं द्रष्टुं शक्नोमि, अयादेशः मम दृष्टौ सिद्धः वर्तते। परन्तु यः अस्मिन् जगति एव नास्ति मम कृते, यस्य अस्तित्वम् एव नास्ति, लोपशाकल्यस्य कः इति एव अहं न जानामि, तर्हि तेन कृतं कार्यमपि कथं जानीयाम् इति चेत् लोपशाकल्यस्य इत्यनेन यः यलोपः विहितः सः यलोपः अत्र असिद्धः भवति। नाम यलोपः नास्ति एव। नाम यलोपः यः वर्तते सः यलोपः आदुगुणः इत्यस्य दृष्टौ नास्ति एव। अतः तत्र यकारः तथैव अस्ति। तर्हि यकारः यदि अस्ति तर्हि का स्थितिः अस्ति? नाम आदुगुणः इत्यस्य सूत्रस्य दृष्टौ का स्थितिः वर्तते? एवं किल? तर्हि तत्र आदुगुणः इत्यस्य कृते, आदुगुणः इत्यनेन यदि गुणः कर्तव्यः तर्हि तस्य कृते किं किम् अपेक्षितम् इति चेत् पूर्वपदस्य अन्ते अवर्णः अपेक्षितः, परपदस्य आरम्भे कश्चन स्वरः अपेक्षितः, यथा इ उ यः कोऽपि, ऋ इति वर्णः वा ल इति वर्णः वा। तर्हि यदि यलोपः असिद्धः वर्तते आदुगुणः इत्यस्य दृष्टौ, तर्हि तस्य दृष्टौ यलोपः असिद्धः नाम कोऽर्थः? नाम यकारस्य लोपः न जातः वर्तते, यकारः तत्र अस्ति इत्यर्थः। कयोः मध्ये? अकार इकारयोः मध्ये। अकार इकारयोः मध्ये क्व अस्ति? य इति चेत् यत्र अस्माभिः हरय इत्यत्र एकारस्य अयादेशः कृतः खलु। हरय इह, तत्र रेफानन्तरं वर्तते अकारः, समीचीनं। तस्मात् परे इकारः अस्ति वा? नास्ति खलु। तस्मात् परे कः वर्तते? पश्यन्तु, भवद्भिः टिप्पणीपुस्तिकायां लिखितम् अस्ति। तस्मात् परतः यकारः वर्तते, इयवर्णः वर्तते। अतः आदुगुणः तत्र पूर्वपदस्य अन्ते अकारं पश्यति, परन्तु ततः परे इकारं न पश्यति। सः तु मध्ये यकारं पश्यन् अस्ति। यकारः मध्ये यदि अस्ति तर्हि सः गुणं कर्तुं न शक्नोति। न शक्नोति यदि, तर्हि हरेः इति रूपमपि न भवति इति अस्ति अत्र युक्तिः। आम्, सः यलोपः अस्माभिः दृश्यते। ये प्रयोक्तारः वर्तन्ते शास्त्रप्रक्रियायाः, शब्दानां शास्त्रप्रक्रियया ये अन्वाख्यानं कुर्वन्तः सन्ति, ते तु पश्यन्ति। वयं पश्यामः यकारस्य लोपः कृतः, अतः हर इह इति दृश्यते, श्रूयते च। परन्तु शास्त्रे तत्र सपादसप्ताध्यायी या वर्तते सा सपादसप्ताध्यायी अर्थात् आदुगुणः इति सूत्रं न पश्यति। किं न पश्यति?
लोपशाकल्यस्य इत्यनेन कृतं यलोपं यकारलोपं न पश्यति। तद्दृष्टौ तु मध्ये यकारः एव अस्ति। अतः हर इत्यत्र रेफोत्रवर्ती यः अकारः, इह इत्यस्य च इकारः, अनयोः अकार इकारयोः मध्ये यकारस्य व्यवधानात् तत्र गुणः न भवति, अपि तु हर इह इत्येव प्रयोगः भवति। यतः लोपः अस्माकं दृष्टौ न तु सपादसप्ताध्यायी इति इत्याख्यस्य शास्त्रस्य दृष्टौ इति एतदर्थं तत्र उच्यते। पश्यन्तु, तेन सपादसप्ताध्यायीं प्रति त्रिपादी असिद्धा। तस्य उदाहरणं मया भवतः पुरतः अत्र स्थापितं। यद्यपि अत्र उदाहरणं नास्ति इति नास्ति, अत्र उदाहरणं तु अस्माभिः सर्वान्ते द्रक्ष्यते। तत्र अकारस्य संवृतविधानम् अथवा इति सूत्रेण यद् विधानं क्रियमाणं वर्तते तद् नाम संवृतत्वविधानं यद् वर्तते, पक्षे प्रक्रियादशायां विवृतत्वम् अपि यद् वर्तते तद् उदाहरणम् अत्र अस्माभिः सर्वान्ते द्रक्ष्यते। परन्तु इदं सर्वमपि सूत्रं भवतां सूक्ष्मतया बुद्धौ प्रविष्टं स्यात्। अतः अहम् अन्यानि शास्त्रे अन्यत्र चर्चितानि उदाहरणानि अपि सरलतया अत्र भवतां कृते आदौ एव वदन्नस्मि, व्याख्यायाः एतत् सूत्रगतायाः व्याख्यायाः अपि आरम्भात् पूर्वम्। अपि च ध्यानेन अत्रैव एते विषयाः बुद्धौ स्थापनीयाः अस्माभिः। कुतः इति चेत् यतोहि अग्रिमेषु प्रकरणेषु एतेषां विचाराणां महती आवश्यकता भविष्यति। अतः अयं सर्वोऽपि भवतां व्याकरणभवनस्य आधारः निर्मीयमाणः वर्तते इति चिन्तयन्तु। अस्तु, तर्हि सूत्रार्थस्य प्रथमं वाक्यं यदस्माभिः पठितं किं, सपादसप्ताध्यायीं प्रति त्रिपाद्यसिद्धा, तस्य अस्माभिः एकस्मिन् सरले उदाहरणे विनियोगः अपि कृतः। तच्च उदाहरणं हर इह इति भवति। तस्मिन् विषये वयम् इतोपि विस्तरेण लोपशाकल्यस्य इति सूत्रं यदा तत्र अग्रे पठिष्यामः सन्धिप्रकरणे, तत्र इतोपि विस्तरेण अत्र चर्चा भविष्यति। तस्य सूत्रस्य अर्थः कथम् आगतः, कथं प्रवृत्तिः भवति इत्यादि सर्वम् अस्माभिः विस्तरेण अग्रे पठनीयं वर्तते। परन्तु सद्यः तु मूलपङ्क्तेः अवगमनाय एतावत् उदाहरणं पर्याप्तम्। इदानीं सूत्रार्थे द्वितीया पङ्क्तिः या वर्तते, सः सूत्रार्थः कथम् आगतः इति तु युक्तिः अग्रे व्याख्यायां चर्चयिष्यते अस्माभिः। परन्तु सद्यः भवताम् अभ्रमाय सरलतया च सूत्रस्य च अवगमनाय सद्यः भवतां पुरतः उदाहरणानि सरलरीत्या उपस्थाप्य अहं मूलसूत्रार्थमेव भवतां बुद्धौ प्रवेशयितुं यतमानः। अस्तु, किमुक्तम् अग्रे, त्रिपाद्यामपि पूर्वं प्रति परं शास्त्रम् असिद्धं स्यात् इति। नाम सपादसप्ताध्यायीं प्रति त्रिपादी असिद्धा इति एकः नियमः। परन्तु त्रिपाद्यामपि नाम त्रिपादी नाम त्रयः पादाः ये वर्तन्ते ते, तत्र त्रिपाद्यामपि पूर्वं यत् शास्त्रं वर्तते, पूर्वं नाम किं, तत्र पूर्वं शास्त्रं तत्प्रति परं शास्त्रम् असिद्धं स्यात्। नाम परं शास्त्रं यद् वर्तते, नाम परतः यद्विद्यमानं शास्त्रं वर्तते तस्य शास्त्रस्य असिद्धत्वं भवति। अर्थात् उदाहरणाय भवतां पुरतः अष्टाध्यायी अस्ति इति अहं भावयामि, यतः मया पूर्वं भवतां कृते एकः परामर्शः दत्तः आसीत्। कौमुदीं पुरतः अष्टाध्यायीं संस्थाप्य एव पठन्तु, विषयः सरलः भविष्यति। अष्टाध्यायीं त्यक्त्वा कौमुदीपाठः अथवा कौमुद्याः स्वाध्यायः, कौमुद्याः अध्ययनं पापाय इत्येव चिन्तनीयं, मम गुरोः उपदेशः वर्तते। किञ्च साक्षात् सूत्रकारेण सह सूत्रकारं प्रति कार्तज्ञ्यम् अपि वर्तते, तावत् चिन्तयन्तु। कृतघ्नता वर्तते अष्टाध्यायीं त्यक्त्वा कौमुद्याः पठनं। सूत्रकारस्य क्रमः आदौ अस्माभिः आदरणीयः, ततः परं कौमुद्यां प्रवृत्तिः कर्तव्या। अतः तदर्थं मया श्रोतॄणां कृते पुनः पुनः अयं परामर्शः दीयते, न्यूनात् न्यूनं प्रतिदिनम् अधिकं न शक्यते यदि एकः पादः वा नियमेन पठनीयः।
द्वात्रिंशत्सु दिनेषु भवताम् अष्टाध्याय्याः एकं पारायणं सम्पन्नं भवति। 32 पादाः वर्तन्ते। एकस्य पादस्य सङ्कल्पं स्वीकुर्वन्तु। एकः पादः नियमेन पठनीयः एव, नान्यथा शरणम्। अहं तु तत्र साप्ताहिकं पारायणं करोमि। तत्र एकस्मिन् दिवसे एकम् अध्यायं पारायणी करोमि। एकस्मिन् दिवसे अध्यायद्वयं पठामि, सप्तमम् अष्टमं च। एवमेव 7 दिनेषु एका आवृत्तिः समग्रायाः अष्टाध्याय्याः पूर्तिं गच्छति। तस्याः महान् लाभः भवति शास्त्रस्य अवगमने, कौमुद्याः अथवा उद्ग्रन्थानां च अवगमने। कुतः? सूत्रक्रमः एकः बुद्धौ भवति। वैयाकरणानां च सविधे सूत्राणि एव सन्ति। सूत्राणि न सन्ति तर्हि किमपि नास्ति इत्येव चिन्तयन्तु। अस्तु। तर्हि सूत्रार्थः कथमुच्यमानः वर्तते? त्रिपाद्यामपि पूर्वं प्रति परं शास्त्रम् असिद्धं स्यात् इति उच्यमानं वर्तते। यथा पश्यन्तु, तत्र अष्टमाध्यायस्य द्वितीयपादात् तत्र त्रिपादी आरब्धा भवति इत्युक्तं खलु। तत्र अष्टाध्यायीं पुरतः स्थापयन्तु, पूर्वत्र सिद्धम् इति पश्यन्तु। ततः अग्रे सूत्राणि पठन्तु, द्वित्राणि सूत्राणि। कानि सूत्राणि? किं सूत्रमस्ति अग्रे? नलोपः सुपस्वरसंज्ञातु विधिषु कृति न मुने उदात्तस्वरितयोर्यणस्वरितोऽनुदात्तस्य एकादेश उदात्तेनोदात्तः स्वरिते स्वरितो वानुदात्ते पदादौ नलोपः प्रातिपदिकां तस्य न संबुद्ध्योः मादुपतहायाश्च मतोर्वोयवादिभ्यः। एवमस्ति किल। कानिचन सूत्राणि मया पठितानि। तत्र किमुच्यते? सूत्रार्थं पश्यन्तु। त्रिपाद्यामपि पूर्वं प्रति परं शास्त्रम् असिद्धं। नाम अत्रापि पूर्वं प्रति परशास्त्रं नास्ति। नाम यथा नलोपः सुपस्वरसंज्ञातु विधिषु द्वितीयं सूत्रं वर्तते, तस्य दृष्टौ ततः अग्रिमं जगत् नास्ति। यत्किमपि नास्ति, अग्रे किमपि अस्ति इति तन्न जानाति। अवगम्यते? यथा सपादसप्ताध्यायी त्रिपादीं न जानाति, अग्रे तस्याः दृष्टौ त्रिपादी अपि काचित् अस्ति वा इति सुतराम् असिद्धत्वं नास्ति एव। एवं किल। एवं त्रिपाद्यां सा स्थितिः प्रत्येकं सूत्रे वर्तते। द्वितीयं सूत्रं वर्तते नलोपः सुपस्वरसंज्ञातु विधिषु। परं शास्त्रं, परं नाम ततः परं विद्यमानं सूत्रमेव न, ततः परं यत्किमपि अवशिष्टं, यावान् शास्त्रभागः अवशिष्टः तत्सर्वम् असिद्धम्। एवमेव न मुने इत्यस्य सूत्रस्य कृते अग्रे उदात्तस्वरितयोर्यणः एकादेश उदात्तेनोदात्तः एतत् किमपि नास्ति। अतः यथा सपादसप्ताध्यायीं प्रति त्रिपादी असिद्धा, तद्वत् त्रिपाद्यामपि पूर्वं शास्त्रं यद् वर्तते तस्य कृते उत्तरं शास्त्रं नास्ति एव। तदेव इत्यनेन सूत्रेण सह जायते वस्तुतः। त्रिपाद्यां वर्तते, अन्तिमं वर्तते, समीचीनं। त्रिपाद्यामपि पूर्वं प्रति परशास्त्रम् असिद्धम् इति। तर्हि अवराकः तादृशः वर्तते। तस्मात् नाम सः सर्वेषामपि दृष्टौ असिद्धः भवति। न तु सपादसप्ताध्यायीं तत्सूत्रं जानाति, न च स्वकीया त्रिपादी एव तत्सूत्रं जानाति। सः सर्वथा सर्वात्मना सर्वेषां दृष्टौ असिद्धं भवति तत्सूत्रम्। अथ इति आदाय तु पश्चात् चर्चा करिष्यते। अहं सद्यः त्रिपाद्यामपि पूर्वं प्रति परशास्त्रम् असिद्धम् इति यदुक्तं तस्य एकम् उदाहरणं भवतां कृते अत्र वदिष्यामि, सरलतया वदिष्यामि, भवताम् अवगमनं स्यात्। अपि च एकः विषयः अत्र इतोपि भवद्भिः स्मर्तव्यः। सः कः विषयः? सपादसप्ताध्यायीं प्रति त्रिपादी असिद्धा, नाम त्रिपादी नास्ति। सपादसप्ताध्यायी त्रिपादीं न जानाति, परन्तु त्रिपादी सपादसप्ताध्यायीं जानाति। एतद् भवन्तः वदेयुः कथं भोः इति चेत् भवद्भिः स्वयमेव अधुना एकम् उदाहरणं दृष्टं। किं? हर इह। तत्र मूलस्थितिः का आसीत्? हरे इह। समीचीनं। तत्र अयादेशः केन कृतः? एचो यवा यावः इत्यनेन कृतः। का स्थितिः जाता? हरय इह।
हरय इह इत्यत्र यकारः लब्धः यकारः आगतः केन कृतः एचो यवायावः इत्यनेन कृतः इति ज्ञानं यदा अस्ति लोपशाकल्यस्य इति त्रिपाद्याः तदा एव खलु तस्याः प्रवृत्तिः जाता। यदि त्रिपाद्याः दृष्टौ सपादसप्ताध्यायी नाभविष्यत् तर्हि तद्दृष्टौ अयादेशः अपि नाभविष्यत्। अयादेशः यदि नास्ति तर्हि यकारः तत्र आगतः वर्तते इति लोपशाकल्यस्य इति न पश्येत्। अवधानेन बुद्धौ स्थापनीयम्। एवं च सपादसप्ताध्यायीं प्रति त्रिपादी असिद्धः, परन्तु एवमेव नियमः क्रियते, त्रिपादीं प्रति सपादसप्ताध्यायी अपि असिद्धः इति तु नास्ति। अतः एतं भ्रमम् आदौ एव बुद्धेः स्थापयन्तु। भारतं श्रीलङ्कां न जानीयात्, परन्तु श्रीलङ्का भारतं जानाति। एवं सपादसप्ताध्यायी त्रिपादीं न जानाति, परन्तु त्रिपादी सम्यक्तया जानाति सपादसप्ताध्यायीं। यत् सपादसप्ताध्यायी का वर्तते, किञ्च तया क्रियते इति त्रिपादी सम्यक्तया जानाति। सैव स्थितिः त्रिपाद्यामपि वर्तते। अत्र पूर्वं शास्त्रं परं शास्त्रं न जानाति, नाम यत् किम् उक्तं पूर्वं प्रति परशास्त्रम् असिद्धं, नाम पूर्वं शास्त्रं यद् वर्तते तस्मात् अनन्तरं विद्यमानं लोकं न जानाति, परन्तु ततः प्राक्तनं लोकं सर्वं जानाति। यथा द्वितीयं सूत्रं तृतीयं सूत्रं पश्यन्तु, अष्टाध्याय्याः द्वितीयपादस्य नमुने इति वर्तते। नमुने इति स्वस्मात् अग्रे किम् अस्ति इति न जानाति, परन्तु ततः प्राक्तनं सूत्रं यद् वर्तते न लोपस्वसर्वं ज्ञातुः विधिषु तज्जानाति पूर्वत्र सिद्धम् इति जानाति, समग्रां च सपादसप्ताध्यायीम् अपि जानाति, परन्तु स्वस्मात् अग्रे किम् अस्ति इति न जानाति। तर्हि आगच्छन्तु अन्ते अ इति सूत्रं प्रति। अ इति सूत्रं स्वस्मात् पूर्वं यद्यद् वर्तते सपादसप्ताध्यायी वा समग्रा त्रिपादी वा सर्वं जानाति, परन्तु तत्सूत्रं कोऽपि न जानाति। न सपादसप्ताध्यायी एव जानाति, न च त्रिपाद्यां विद्यमानानि तत्सूत्रं विहाय अन्यानि सूत्राणि तत्सूत्रं जानाति। एवं किल? आम्, तेन ततः अग्रे किमपि ज्ञातव्यम् इति नास्ति। कुतः? यतः ततः अग्रे किमपि नास्ति एव। अ इति अन्तिमं सूत्रं। यदि ततः अग्रे किमपि अभविष्यत् तर्हि अपि तन्न ज्ञातुं शक्नोति स्म। कुतः? पूर्वं प्रति परशास्त्रस्य असिद्धत्वम्। अतः अ इति सूत्रं सर्वेषाम् अपि दृष्टौ असिद्धं भवति। अस्तु, अ इति सूत्रं प्रति एव अस्माभिः आगन्तव्यं वर्तते। विचारः अस्माकं प्रचलति संवृतत्वस्य विवृतत्वस्य च। कस्य? अकारस्य। अकारस्य संवृतत्वस्य अकारस्य च विवृतत्वस्य विचारः प्रचलति। तत्रैव अस्माभिः आगन्तव्यं वर्तते। परन्तु एतावत् सूत्रार्थं बोधयित्वा भवतां कृते अत्र द्वितीयः नाम सूत्रार्थस्य यद् द्वितीयं वाक्यं वर्तते तत्सम्बन्धि उदाहरणम् अपि एकं भवतां सविधे उपस्थापयितुम् इच्छामि। तद् यत्नेन अधुनैव अवगच्छन्तु। व्याख्यायाम् अग्रे सरलता भविष्यति। अपि च अन्ये ये सिद्धान्ताः अत्युपयोगिनः व्याख्यायां चर्चिताः वर्तन्ते तेषाम् अवगमनायापि भवतां सौकर्यं भविष्यति। अस्तु, तर्हि यथा प्रथमस्य सूत्रार्थस्य वाक्यस्य मया उदाहरणं बोधितं उदाहरणम् उक्तं भवतां सविधे, तद्वद् इदानीं द्वितीयस्य उदाहरणं स्वीकृत्य अहं विचारं करिष्यामि। व्याख्यायां सः विचारः आगमिष्यति, परन्तु सद्यः व्याख्यातः मनः अपाकृत्य शृण्वन्तु। टिप्पणीपुस्तिकां पुरतः संस्थाप्य लेखनीं च गृहीत्वा। अस्तु, तत्र एकम् उदाहरणं वर्तते। किम् उक्तम् इति। यदि मम उच्चारणेन स्पष्टता न जायते तर्हि व्याख्यायाम् इदम् उदाहरणम् अस्ति। येषां सविधे भवतां सविधे तत्र मोतिलाल् बनारसीदास् प्रकाशनं वर्तते कौमुद्याः, तस्य 20तमे पृष्ठे अधस्तात् एका, द्वितीया, तृतीया, चतुर्थी, पञ्चमी, षष्ठी पङ्क्तिः अस्ति। अधस्तात् बालमनोरमां व्याख्यायाः अधस्तात् षष्ठी पङ्क्तिः वर्तते। तस्यां षष्ठ्यां पङ्क्तौ उदाहरणम् उक्तमस्ति। पङ्क्तिः अस्ति तथा सति किमु उक्तं किम् उक्तम् इत्यत्र अस्माभिः उदाहरणं किं साधनीयं वर्तते? किम् उक्तं विकल्पेन उदाहरणद्वयं यद्यपि भवति, किमु उक्तम् इति एकम् उदाहरणं वर्तते, किम् उक्तम् इति अन्यद् उदाहरणं वर्तते। समीचीनं। टिप्पणीपुस्तिकायाम्
उपरि एतद् उदाहरणं स्पष्टतया लिखन्तु आदौ किमु उक्तम् इति। तत्रैव उदाहरणान्तरम् एतदपि लिखन्तु किम् उक्तम् इति। तर्हि किम् उक्तमिति स्पष्टतया लिखन्तु। किम् भुक्तम् इति नास्ति, बकारः नास्ति, वकारः वर्तते। किम् उक्तम् इति कि अर्धमकारः उक्तम् इति संयुक्तमेव लिखन्तु। यथा पुस्तके दृश्यते तथैव लिखन्तु। अस्तु, अत्र एतद् उदाहरणद्वयस्य अस्माभिः सिद्धिः कर्तव्या वर्तते। विकल्पेन भविष्यति। किमु उक्तम् इति एकं रूपं साधनीयं वर्तते, किम् उक्तम् इति अपरं रूपं साधनीयं वर्तते। समीचीनं। तत्र स्थितिः कथं भवति चेत् स्थितिं लिखन्तु। किं मकारान्तं पदं लिखन्तु किम् इति। ततः अग्रे किञ्चित् स्पेस् दत्वा लिखन्तु उ ह्रस्व उकारः उ इति। ततः अग्रे किञ्चित् स्पेस् दत्वा लिखन्तु उक्तम्। अस्माकम् एषा स्थितिः वर्तते। एतां स्थितिम् आदाय अस्माभिः रूपसिद्धिः कर्तव्या वर्तते। रूपद्वयं च किं निर्मातव्यं वर्तते तदपि बुद्धौ भवतु। तद्भवद्भिः उपरि लिखितमेव टिप्पणीपुस्तिकायां किमु उक्तं किम् उक्तम् इति। तस्य एतद् रूपप्रयोगद्वयस्यापि स्थितिः भवति एषा किम् उ उक्तं। समीचीनम्। अत्र मध्ये यः भवद्भिः उ इति लिखितः खलु, सः एकः निपातः वर्तते अथवा अव्ययं वर्तते। ञित् निपातः वर्तते सः। ञ इति यस्य सः ञित्। उञ इति कः, तस्य नाम कः किं भवति वस्तुतः उञ इति। तस्य ञकारस्य लोपः भवति। उ इत्येव परिगण्यते व्यवहारे। समीचीनं। तत्र किम् इत्यस्मिन् यः विद्यते मकारः, तेन मकारेण सह एतम् उकारं संयोज्य लिखन्तु किमु उक्तम् इति एकः प्रयोगः तु सिद्धः। एवं खलु, किमु उक्तम् इति एकः प्रयोगः सिद्धः। इदानीं द्वितीयः साधनीयः वर्तते किम् उक्तम् इति। समीचीनं। तत्र स्थितिः सा एव किम् उक्तम् इत्यवस्थायां एकं सूत्रं, द्वितीयस्य प्रयोगस्य सिद्धिं कुर्वन्तः स्मः। एकः प्रयोगः सिद्धः, कः किमु उक्तम्। इदानीं द्वितीयस्य सिद्धिः अस्माभिः क्रियमाणः वर्तते। द्वितीयः प्रयोगः कः, किम् उक्तं। तत्र स्थितिः का, किम् उक्तं। तत्र एकं सूत्रं वर्तते, मय उञो वो वा। किं सूत्रं, मय उञो वो वा इति। समीचीनं। तेन सूत्रेण अत्र यः उञ वर्तते अर्थात् उ इति यः वर्तते, समीचीनं, तस्य उ इत्यस्य स्थाने व इति आदेशः क्रियते। हलन्त व इति। तर्हि का स्थितिः जाता, उकारस्य स्थाने यदि व इति आदेशः कृतः तर्हि का स्थितिः जाता, किं मकारान्तं किं व हलन्त हल् रूपः व उ स्थाने एषः व विहितः, किं व उक्तम् इति स्थितिः जाता। इति स्थितिः लब्धः चेत् रूपं सिद्धं। पश्यन्तु, एतत् संयोज्य लिखन्तु किम् उक्तम् इति सिद्धम् इति प्रयोगः अपेक्षितः। किम् उक्तम् इति सिद्ध्यति। समीचीनम्। आम्, अत्र उकारस्य नाम उ इति यः वर्तते उञ इति निपातः, तस्य स्थाने व इति आदेशः केन सूत्रेण कृतः इति मया किं सूत्रम् उक्तं, मय उञो वो वा। समीचीनं। तत्सूत्रम् अष्टाध्याय्यां कुत्र वर्तते इति स्पष्टतया ज्ञानं भवेत् अस्माकम्। अतः दक्षिणतः तस्य सूत्रसङ्ख्यां लिखन्तु। किम्, अष्टमाध्यायः भवति, तृतीयः पादः भवति, 33 इदं सूत्रं भवति। 8:3:33। समीचीनं। तर्हि का स्थितिः जाता। अस्तु, न स्थितिः तु जाता, रूपमपि साधितं, परन्तु सैद्धान्तिकः विचारः अत्र विचारणीयः वर्तते। नाम वकारादेशानन्तरं या स्थितिः वर्तते अस्माकं सविधे, किं व उक्तम् इत्यवस्थायां तत्र कश्चन विचारः अस्माकं प्रवर्त्स्यति। अस्तु, अत्र
वकारादेशः केन कृतः? मय उञो वो वा। कुत्र तत् सूत्रं पठ्यते? त्रिपाद्याम् अष्टमाध्यायस्य तृतीयपादस्य त्रयस्त्रिंशं सूत्रं वर्तते। समीचीनम्। इदानीं किं व उक्तम् इत्यवस्थायाम् अत्र किम् इत्यस्य यः मकारः वर्तते तस्य म वर्णस्य स्थाने अनुस्वारस्य प्राप्तिः भवेत् न? अनुस्वारः भवेत् इति अस्माकं भाति। मोनुस्वारः इति सूत्रं दृष्ट्वा मोनुस्वारः इति किं वदति? मान्तस्य पदस्य अनुस्वारः भवेत् हलिपरतः। मान्तं पदं किं वर्तते? किम् इति वर्तते। तत्र मकारः वर्तते, नाम मकारान्तं पदं किम् इति वर्तते, तस्य अन्ते मकारः वर्तते। तस्य मकारस्य अनुस्वारं करोति। कः करोति? मोनुस्वारः इति करोति। कदा करोति? यदा हल् परतः भवति। अत्र हल् परतः दृश्यते खलु। कः सः? व। केन विहितः? मय उञो वो वा इत्यनेन विहितः। एवञ्च मकारस्य यदि अनुस्वारः स्यात् तर्हि रूपं किं स्यात्? किम् उक्तं? तत्तु अनिष्टं रूपं, नापेक्षितं। यथा गते उदाहरणे अस्माभिः हरेव इति अनिष्टं भवति इत्युक्तम्। एवमेव किम् उक्तं न अनुस्वारयुक्तं रूपं किम् उक्तम् इति अनिष्टं रूपं। रूपमपेक्षितं मकारयुक्तम् एव। किम् उक्तम् इत्येव रूपमपेक्षितं। समीचीनं। तर्हि मोनुस्वारः इत्यस्य अत्र निवृत्तिः कथं स्यात्? प्राप्तिः जायमाना वर्तते, निवृत्तिः कथं स्यात् इति चेत् भोः मित्रमणे अत्र प्राप्तिरेव नास्ति, निवृत्तिः कथं? कथं भोः प्राप्तिः कुतः नास्ति? हल् अस्ति खलु अग्रे व इति आदेशः कृतः इति चेत् शृणोतु। मोनुस्वारः इति सूत्रं कुत्र वर्तते? त्रिपाद्याम् इति चेत् तस्य स्थितिः सम्यक् ज्ञातव्या। क्व तत् सूत्रं वर्तते इति चेत् अष्टमाध्यायस्य तृतीयपादस्य त्रयोविंशतितमं सूत्रं तत्। सम्यक्तया यत्र मय उञो वो वा इत्यस्य सूत्रसङ्ख्या भवद्भिः लिखिता दक्षिणतः तस्य अधः एव मोनुस्वारः इति विलिख्य तस्य सूत्रमपि स्पष्टतया लिखन्तु। 8.3.23 समीचीनम्। 8.3.23। तर्हि उभयोः मध्ये किं पूर्वं शास्त्रं वदन्तु? मोनुस्वारः। किमर्थं? यतः त्रयोविंशतितमं सूत्रं। किं परं शास्त्रं वदन्तु? मय उञो वो वा, येन व इति विधानं कृतं। कस्य स्थाने? उ इत्यस्य स्थाने। तर्हि सूत्रार्थं पश्यन्तु। इदानीं पूर्वत्र सिद्धमित्यस्य सूत्रार्थस्य द्वितीयं वाक्यं पश्यन्तु। त्रिपाद्यामपि पूर्वं प्रति परशास्त्रम् असिद्धम् इति। नाम मोनुस्वारः इति सूत्रस्य दृष्टौ अत्र परशास्त्रं यद् वर्तते, मोनुस्वारः इति सूत्रानन्तरं प्रपञ्चं यत्किमपि नास्ति। नाम मोनुस्वारः इति 23 सूत्रं वर्तते तृतीयपादस्य। ततः अग्रे यत्किमपि नास्ति एव, तदेव सः आत्मानमेव अन्तिमं पश्यति। ततः अग्रे किमपि नास्ति एव। तर्हि ततः अग्रे यदि किमपि नास्ति एव तर्हि तद्दृष्टौ मय उञो वो वा इति सूत्रमपि नास्ति। तर्हि मय उञो वो वा इत्यनेन सूत्रेण विहितं यद् वत्वम् अर्थात् वकारादेशः यः विहितः कस्य स्थाने? उकारस्य स्थाने, सः अपि मोनुस्वारः इत्यस्य सूत्रस्य दृष्टौ नास्ति। सः तर्हि अग्रे उकारस्य स्थाने वकारादेशः यः कृतः तं वकारं न पश्यति, परन्तु उकारमेव पश्यति। उकारः तु कश्चन स्वरः। स्वरे परतः तु मोनुस्वारः अनुस्वारविधानं न करोति। तत्तु हलिपरतः एव तत्र अनुस्वारविधानं करोति। यथा विद्यालयं गच्छति इत्यादौ न वा? अतः त्रिपाद्यामपि पूर्वं प्रति परशास्त्रं, नाम त्रिपाद्यामपि पूर्वं शास्त्रं वर्तते यद् मोनुस्वारः अत्र तद्दृष्टौ परशास्त्रं नाम मय उञो वो वा इति शास्त्रं नास्ति। अतः तेन उ स्थाने व इति आदेशः यः कृतः वर्तते सः नास्ति एव, सर्वथा एव नास्ति। अतः नास्ति इति कृत्वैव तत्र मोनुस्वारः इति व्यञ्जनं परतः न पश्यति। वकाररूपिणं व्यञ्जनं परतः न पश्यति, अपि तु उकाररूपं स्वरम् एव पश्यति इति कृत्वा सः मकारः तत्र तथैव तिष्ठति। अतः किम् उक्तम् इत्यस्मिन् प्रयोगे मकारः तथैव तिष्ठति, तस्य हानिः न भवति। इष्टः प्रयोगश्च वाङ्मये व्यवहृतः शिष्टैः वैदिकादिवाङ्मये व्यवहृतः यः प्रयोगः सः प्रयोगः रक्षितः भवति। अतः एषा
इदं विधानं पाणिनिना क्रियते त्रिपाद्याम् अपि पूर्वं प्रति परशास्त्रम् असिद्धम्। आम्, त्रिपाद्यामपि पूर्वं प्रति परशास्त्रम् असिद्धम् इति एष सूत्रार्थः कुतः लब्धः इति एतदर्थं तु वयम् इदानीं व्याख्यायां प्रवेक्ष्यामः। भवतां सरलतया तत्र अवबोधो भवतु इति आदौ एव सूत्रार्थम् उक्त्वा अहम् उदाहरणानि भवतां पुरतः उपस्थापितवान् अस्मि। इतोपि पूर्वत्र सिद्धमिति सूत्रम् आदाय अस्माभिः व्याख्यारीत्या पठनीयं वर्तते। अद्य एतावान् विषयः यः अस्माभिः चर्चितः तं विषयं बुद्धौ स्थापयन्तु। अग्रे वयम् इतोपि सर्वान् विचारान् यावत् शक्यम् अवगमिष्यामः। एतावता एव उक्त्वा अद्यतनपाठः अत्रैव उपसंह्रियते मया। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च त्रयोविंशः पाठः संज्ञाप्रकरणस्य समाप्तिं गतः। सर्वेभ्यः श्रोतृभ्यः नमः।